आजादी के अमृत महोत्सव में अंतर्राष्ट्रीय योग दिवस 2022 के अवसर पर श्रीमद् भगवद गीता युक्त योगाभ्यास 16वीं वाहिनी के हिमवीर द्वारा प्रस्तुति। ओम श्री हरि, ओम श्री हरि। वसुदेव सुतं देवं, वसुदेव सुतं देवं। कंसचाणूरमर्दनम्, कंसचाणूरमर्दनम्। देवकी परमानंदम्, देवकी परमानंदम्। कृष्णं वंदे जगद्गुरुं, कृष्णं वंदे जगद्गुरुं। ओम श्री परमात्मने नमः, ओम श्री परमात्मने नमः। श्रीमद् भगवत गीता, श्रीमद् भगवत गीता। अथ द्वादशो अध्यायः, अथ द्वादशो अध्यायः। अर्जुन उवाच, अर्जुन उवाच। एवं सततयुक्ताये, एवं सततयुक्ताये। भक्तास्त्वां पर्युपासते, भक्तास्त्वां पर्युपासते। ये चाप्यक्षरमव्यक्त तेषाङ्के योगवित्तमाः, तेषाङ्के योगवित्तमाः। श्रीभगवानुवाच, श्रीभगवानुवाच। मय्यावेश्यमनो येमान्, मय्यावेश्यमनो येमान्। नित्ययुक्ता उपासते, नित्ययुक्ता उपासते। श्रद्धया परयोपेता, श्रद्धया परयोपेता। ते मे युक्ततमा मताः, ते मे युक्ततमा मताः। ये त्वक्षरमनिर्दिश्यम्, ये त्वक्षरमनिर्दिश्यम्। अव्यक्तं पर्युपासते, अव्यक्तं पर्युपासते। सर्वत्र गमचिन्त्यं च, सर्वत्र गमचिन्त्यं च। कूटस्थमचलं ध्रुवं, कूटस्थमचलं ध्रुवं। सन्नियमेन्द्रियग्रामम्, सन्नियमेन्द्रियग्रामम्। सर्वत्र समबुद्धयः, सर्वत्र समबुद्धयः। ते प्राप्नुवन्ति मामेव, ते प्राप्नुवन्ति मामेव। सर्वभूतहिते रताः, सर्वभूतहिते रताः। क्लेशोऽधिगतरस्तेषाम्, क्लेशोऽधिगतरस्तेषाम्। अव्यक्तासक्तचेतसाम्, अव्यक्तासक्तचेतसाम्। अव्यक्ता हि गतिर्दुःखन्, अव्यक्ता हि गतिर्दुःखन्। देहवब्धिरवाप्यते, देहवब्धिरवाप्यते। ये तु सर्वाणि कर्माणि, ये तु सर्वाणि कर्माणि। मयि सन्न्यस्य मत्पराः, मयि सन्न्यस्य मत्पराः। अनन्येनैव योगेन, अनन्येनैव योगेन। मां ध्यायन्त उपासते, मां ध्यायन्त उपासते। तेषामहं समुद्धर्ता, तेषामहं समुद्धर्ता। मृत्युसंसारसागरात्, मृत्युसंसारसागरात्। भवामि न चिरात् पार्थ, भवामि न चिरात् पार्थ। मय्यावेशितचेतसाम्, मय्यावेशितचेतसाम्। मय्येव मन आदत्स्व, मय्येव मन आदत्स्व। मयि बुद्धिं निवेशय, मयि बुद्धिं निवेशय। निवसिष्यसि मय्येव, निवसिष्यसि मय्येव। अत ऊर्ध्वं न संशयः, अत ऊर्ध्वं न संशयः। अधचित्तं समादातुं, अधचित्तं समादातुं। न शक्नोषि मयि स्थिरं, न शक्नोषि मयि स्थिरं। अभ्यासयोगेन ततो, अभ्यासयोगेन ततो। मामिच्छाप्तुं धनञ्जय, मामिच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि, अभ्यासेऽप्यसमर्थोऽसि। मत्कर्म परमो भव, मत्कर्म परमो भव। मदर्थमपि कर्मापि, मदर्थमपि कर्माणि।
पूर्वं सिद्धिमवाप्स्यसि पूर्वं सिद्धिमवाप्स्यसि अदैतदप्यशक्तोऽसि अदैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् श्रेयो हि ज्ञानमभ्यासात् ध्यानात् ज्ञानं विशिष्यते ध्यानं विशिष्यते ध्यानात् कर्मफलत्याग ध्यानात् कर्मफलत्याग त्यागात् शान्तिरनन्तरम् त्यागात् शान्तिरनन्तरम् अद्वेष्टाः सर्वभूतानाम् अद्वेष्टाः सर्वभूतानाम् मैत्रः करुण एव च निर्ममो निरहंकार निर्ममो निरहंकार समदुःखः सुखक्षमी संतुष्टः सततं योगी संतुष्टः सततं योगी यतात्मा दृढनिश्चयः यतात्मा दृढनिश्चयः मय्यर्पितमनोबुद्धिर् मय्यर्पितमनोबुद्धिर् यो मद्भक्तः समे प्रियः यो मद्भक्तः यस्मान्नो द्युजते लोको यस्मान्नो द्युजते लोको लोकान्नो द्युजते च यः लोकान्नो द्युजते च यः हर्षामर्षभयोद्वेगे हर्षामर्षभयोद्वेगे मुक्तो यः स च मे प्रियः मुक्तो यः स च मे प्रियः अनपेक्षसुचिर्दक्ष अनपेक्षसुचिर्दक्ष उदासीनो गतव्यतः उदासीनो गतव्यतः सर्वारम्भ परित्यागी सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति न शोचति न काङ्क्षति शुभाशुभ परित्यागी शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः भक्तिमान्यः स मे प्रियः समशत्रौ च मित्रे च तदामानापमानयोः शीतोष्णसुखदुःखेषु समस्सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर् भक्तिमान्मे प्रियो नरः भक्तिमान्मे प्रियो नरः येतु धर्म्यामृतमिदम् येतु धर्म्यामृतमिदम् यदोक्तं पर्युपासते यदोक्तं पर्युपासते श्रद्धदानामत्परमा श्रद्धदानामत्परमा भक्तास्तेतीव मे प्रियाः भक्तास्तेतीव मे प्रियाः ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासु श्रीमद्भगवद्गीतासु उपनिषत्सु उपनिषत्सु ब्रह्मविद्यायां ब्रह्मविद्यायां योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम भक्तियोगो नाम द्वादशोऽध्यायः द्वादशोऽध्यायः हरये नमः हरये नमः हरये नमः हरये नमः हरये नमः हरये नमः श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।